श्रीगणेशाय नमः। अथ पितृगीता। चित्तं च वित्तं च नृणां विशुद्धं, सस्तश्च कालः कथितो विधिश्च। पात्रं यथोक्तं परमा च भक्तिः, नृणां प्रयच्छन्ति अभिवाञ्छितानि। पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा। श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना। अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः। अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति। रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति प्रेभ्यो अस्मान् उद्दिश्य दास्यति। अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति प्राज्ञान्। तन्मात्रविभुवो नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां। तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति। तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति। यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति। सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति। न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितॄन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य। इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। चित्तं च वित्तं च नृणां विशुद्धं, सस्तश्च कालः कथितो विधिश्च। पात्रं यथोक्तं परमा च भक्तिः, नृणां प्रयच्छन्ति अभिवाञ्छितानि। पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा। श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना। अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः। अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति। रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति प्रेभ्यो अस्मान् उद्दिश्य दास्यति। अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति प्राज्ञान्। तन्मात्रविभुवो नरः असमर्थः अन्नदानस्य
वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्नेन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञान् तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत्
पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि। पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना। अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति। रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति। अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञान् तन्मात्रविभुवो नरः। असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां। तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति। तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति। यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति। सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति। न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य। इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि। पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना। अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति। रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति। अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञान्
तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्नेन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राग्र्यान् तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि
तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत्पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् यो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञान् तन्मात्रविभुवो नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धस्य योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत्पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् यो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति
अन्नेन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राग्र्यान् तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् योनिर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्नेन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राग्र्यान् तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति
न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितॄन् नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् यो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति विप्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति विप्राज्ञान् तन्मात्रविभुवो नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मान् भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितॄन् नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् यो निर्वपिष्यति रत्नवस्त्रमहायानं
सर्वं भोगादिकं वसु व्यवभेषति प्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति प्राज्ञान् तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मां भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः चित्तं च वित्तं च नृणां विशुद्धं सस्तश्च कालः कथितो विधिश्च पात्रं यथोक्तं परमा च भक्तिः नृणां प्रयच्छन्ति अभिवाञ्छितानि पितृगीताः तथैवात्र श्लोकातान् शृणु सत्तमा श्रुत्वा तथैव भविता भाव्यं तत्र विधात्मना अपि धान्यः कुले जायात् अस्माकं मतिमान् नरः अकुर्वन् वित्तसाठ्यं यः पिण्डान् यो निर्वपिष्यति रत्नवस्त्रमहायानं सर्वं भोगादिकं वसु व्यवभेषति प्रेभ्यो अस्मान् उद्दिश्य दास्यति अन्येन वा यथाशक्त्या कालेऽस्मिन् भक्तिनम्रधीः भोजयिष्यति प्राज्ञान् तन्मात्रविभुः नरः असमर्थः अन्नदानस्य वन्यसाकं स्वशक्तितः प्रदास्यति द्विजाग्रेभ्यः स्वल्पां यो वापि दक्षिणां तत्रापि असामर्थ्य युतः कराग्राग्रस्थितान् तिलान् प्रणम्य द्विजमुख्याय कस्मैचिद् द्विजदास्यति तिलैः सप्ताष्टभिर्वापि समवेतां जलाञ्जलिं भक्तिनम्रः समुद्दिश्य यप्यस्माकं सम्प्रदास्यति यथा कुतश्चिन् सम्प्राप्य गोभ्यो वापि गवाह्निकम् अभावे प्रणयत्यस्मां भक्त्या युक्तः प्रदास्यति सर्वाभावे वनं गत्वा कक्षामूलप्रदर्शकः
सूर्यादिलोकपालानाम् इदम् उच्चैः पठिष्यति। न मेऽस्ति वित्तं न धनं न चान्यत् श्राद्धश्च योग्यं स्वपितृन्नतोऽस्मि। तृप्यन्तु भक्त्या पितरो मयैतौ भुजौ ततौ वर्त्मनि मारुतस्य। इत्येतत् पितृभिर्गीतं भावाभावप्रयोजनं कृतं तेन भवेत् श्राद्धं य एवं कुरुते द्विजः। इति श्री पितृगीता सम्पूर्णम्।